वरुणस्य ऋतसदनमसि वरुणस्य ऋतसदनमासीत् त्वां गन्धर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वां बहुते भूपति बराबर संजय त्वां गन्धर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतिः धान्यवृक्षेभ्यः जाः फलिनिर्जाय फलापुष्पाजाश्च पुष्पिणीः बृहस्पतिः प्रसुस्त्वानो हिरण्यगर्भगर्भस्थमेम बीजं विभावसो अनन्तपुण्यफलद तस्य सेतो निखदनं पर्णेवो वसतिष्ठिता गोभादित्किलाजसथनवपूरुखम् पूर्णादर्वी परापतसु पूर्णादर्वी परापतसु पूर्णा पुनरापत वस्नेव विक्रीडावः ईखमुरजगुसतक्रतो गतवाजामि ब्रह्मणा वन्दमान सदा शास्त्रे यजमानो हविर्भिः हयमानो आयुः प्रमोखी अपाम्बते वरुणं संगं सपरिवारं सायुधं सशक्तिकमाह्वयामि स्थापयामि नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुभाचस्ताय शासनाय जलादिनाथाय नमो नमस्ते वासवाणी नमस्तुभ्यं पद्मिनी जीवनाय कं यावत् कर्म समाप्ति स्यात् तावत् संस्थिरो भवा नमस्करोमि।